नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघु कथायाः द्वितीय भागस्य विषये जानीमः। लघुकथायाः द्वितीय भागस्य शीर्षकस्य नाम इत्थं भवति यथा प्रेम एव संबंधं सृजति। एकस्मिन् ग्रामे वरुण नाम्ना कश्चन नवयुवकः आसीत्। तस्य विवाहस्य एकवर्षात् परं माता पुत्रमुक्तवती। पुत्र अहं तीर्थयात्रां प्रति गन्तुमिच्छामि इति। पुत्रः उक्तवान्, मन्निकटे पर्याप्तं धनं नास्ति, येनाहं त्वां तीर्थयात्रां प्रेषयिष्यामि इति। एतत् सर्वं विषयं पुत्रस्य पत्नी अश्रुणोत्। सा झटित्येव स्वग्रीवातः मङ्गलसूत्रं निष्कास्य श्वशुः हस्तयो समर्प्य उक्तवती, मातः त्वं तीर्थयात्रां प्रति गन्तुमिच्छसि खलु? अतः एतदेव मङ्गलसूत्रं विक्रीय तीर्थयात्रां प्रति गच्छ। एतदेव दृष्ट्वा श्वशुः पुत्रवधूम् अवोचत्, अये वरुण, मयि यावतीं भक्तिं करोति ततोप्यधिकां भक्तिं त्वं मयि करोषि। अतः कन्ये त्वामहं त्यक्त्वा क्व गच्छामि? तव श्रद्धा एव मम तीर्थस्वरूपा भवति। एक सप्ताहात् परं श्वशुः श्रुतवती एकं लोकयानं काश्मीरं गच्छति। तत्र एकस्याः चीटिकायाः मूल्यं 500 रूप्यकाणि भवन्ति। श्वशुः पठितुं तथा लिखितुं च असमर्था आसीत्, किन्तु जनानां हावभावात् सम्पूर्ण विषयं ज्ञातवती। अतः सा स्वहस्ताभ्यां कंकणमुन्मोच्य पुत्रवधूम् आहूय उक्तवती, अद्य युवयोः इत्युक्ते पुत्रवधोः विवाहस्य एकवर्षं सञ्जातम्। अस्मिन् अवसरे द्वौ इत्युक्ते वधूवरौ काश्मीरं गत्वा आगच्छताम्। श्वशुमुखाद् वचनमिदं श्रुत्वा वधूः आनन्दगद्गदयुक्तां कृतज्ञतां प्राकट्य अवदत्, मम माता
मयि यावन्तं स्नेहमकरोत् ततोप्यधिकं स्नेहं त्वम् इत्युक्ते स्वसु मयि करोषि अस्मात् भवत्याः चरणम् एव मत्कृते काश्मीरं भवति अतः अहं कुत्रापि न गच्छामि। शिक्षा अतः स्नेह भक्ति प्रेमभिः सुख शांति संपन्न संतोष काश्मीर तीर्थयात्रादीनि सर्वाणि अस्माभिः प्राप्तुं शक्यन्ते। अद्य एतावत्पर्यन्तं लघुकथाकाव्यस्य द्वितीयभागस्य विषये श्रुतवन्तः। श्वः तृतीयभागस्य विषये वयं ज्ञास्यामः। धन्यवादाः। नमो नमः।